इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्। अग्रणीः इति पदं प्रथमं नाम अगिगतौ इति कश्चित् धातुः तस्मात् रन् प्रत्ययः तेन अग्रम् इति शब्दो लभ्यते। अग्रं नयति इति अग्रणीः इति अग्रणीः इति पदस्य व्युत्पत्तिः। अग्रं नयति इत्यस्य अर्थः कः इत्युक्ते अग्रम् इति शब्देन प्रकृष्टं पदम् उत्कृष्टं स्थानम् इति विवक्षा कर्तव्या। तादृशं स्थानं प्रति सज्जनान् नयति भगवान् इति कृत्वा अग्रणीः इत्युच्यते। अग्रण्यै नमः। अनन्तरं ग्रामणीः। ग्रामणीः अत्र ग्रसु अदने इति धातुः तस्मात् धातोः ग्रामशब्दो जायते। ग्रामं नयति इति ग्रामणीः। नयति इत्यत्र रक्षति इति अर्थः स्वीकर्तव्यः। एवञ्च ग्रामादीन् रक्षति ग्रामशब्देन भूतसमुदायः इत्यपि ग्रहीतुं शक्यते। एवञ्च ग्रामं रक्षति इति ग्रामणीः। उभयत्रापि अग्रणीः इत्यत्र ग्रामणीः इत्यत्र च नीञ् प्रापणे इति धातुः तस्य क्विबन्तरूपं स्वीकर्तव्यम्। ग्रामण्यै नमः। अनन्तरं श्रीमान्। श्रीञ् धातोः श्रीः इत्युक्ते ऐश्वर्यं कान्तिः। श्रीः अस्य अस्ति इति श्रीमान्। मतु प्रत्ययः पूर्वमेव अयं शब्दः आगतः। श्रीमते नमः। अनन्तरं न्यायः। न्यायः इत्यत्र तर्कः न्यायशब्देन उच्यते। प्रमाणानुग्राहकस्तर्को न्यायः इति। नीयति इति न्यायः। निश्चिनोति अथवा न्येति अनेन इति न्यायः। येन तत्त्वं निश्चिनोति येन करणेन तत्करणं न्यायः इत्युच्यते। नि एति नि उपसर्गपूर्वक इन् धातुः इन् गतौ इति गत्यर्थकधातुः। गत्यर्थकधातूनां ज्ञानार्थकत्वमस्ति। नि पूर्वक इन् धातोः करणे घञ् इति स्वीक्रियते। न्यायः इति शब्दो भवति घञ् प्रत्ययः। न्यायाय नमः। अनन्तरं नेता। नेता इत्युक्ते अत्रापि नीञ् धातुः नीञ् प्रापणे इति धातोः त्रिजन्तरूपं नेता इति। सर्वेषां जगतां नायकः नियन्ता इत्येव अर्थो भवति नेता। नेत्रे नमः इति चतुर्थ्यां प्रयोक्तव्यम्। अनन्तरं समीरणः इति नाम सर्वाणि भूतानि चेष्टयति इति समीरणः। अत्र ईरगतौ इति धातुः ईरगतौ इति धातुः अथवा ईरक्षेपे इति धातुः धातुद्वयं वर्तते। तत्र कर्तरि अर्थे ल्युट् प्रत्ययः ईरणः इति शब्दो लभ्यते। तम् इति उपसर्गस्य योजने समीरणः इति शब्दो भवति। सम्यक् ईरयति चेष्टयति प्रवर्तयति सर्वाणि भूतानि प्रवर्तयति इति समीरणः। समीरणशब्दः लोकप्रसिद्धरीत्या वदामश्चेत् वायोः पर्यायशब्दः। तत् तादात्म्यं भगवति आरोप्य अथवा तदीयं स्वभावं भगवति आलोच्य समीरणः इति भगवान् स्तूयते। समीरणाय नमः। अनन्तरं सहस्रमूर्धा। सहस्रमूर्धा सहस्राणि मूर्धानः अस्य सन्ति इति सहस्रमूर्धा। मूर्धा मूर्धानौ मूर्धानः इति पदं रूपं भवति रूपाणि भवन्ति। सहस्राणि मूर्धानः यस्य भगवतः वर्तन्ते सहस्रशीर्षा पुरुषः इत्यादि श्रुत्युक्तरीत्या सर्वेषां भूतानां यानि शिरांसि तानि शिरांसि भगवत एव शिरांसि इत्येवं कल्पनं कृत्वा इदम् उच्यते। एवञ्च भगवतः सर्वात्मकत्वात् विश्वरूपधरो भगवान् सहस्रशीर्षा इति स्तूयते। स एव अर्थः अत्रापि सहस्रमूर्धा इति। अनन्तरं विश्वात्मा। विश्वशब्दः बहुवारम् उक्तः। विश्वस्य आत्मा विश्वात्मा इत्येव अत्र विग्रहः। अधिकं वक्तव्यं किमपि नास्ति। विश्वस्य आत्मा। विश्वस्य आत्मा इत्युक्ते प्रधानभूतः नियन्ता इत्यर्थो भवति। विश्वात्मने नमः इति चतुर्थ्यां प्रयोक्तव्यम्। अनन्तरं सहस्राक्षः। इदमपि सहस्रशीर्षा पुरुषः सहस्राक्षः इत्यत्र श्रुतौ एव अग्रिमं पदं प्रयुक्तं
तदेव अत्र अनूदितमस्ति सहस्राक्षः इति। विग्रहस्तु सहस्राणि अक्षीणि यस्य सः, यस्य भगवतः सहस्राणि अक्षीणि, तत्रापि सहस्रम् इति शब्दः बहुत्वपर्यायः, बहु इत्यर्थः। विशिष्य सहस्रसङ्ख्याकत्वे कोऽपि विशेषो नास्ति, अनन्तानि इत्यर्थः। अनन्तानि नेत्राणि यस्य इत्युक्ते यावन्ति नेत्राणि प्राणिनां ब्रह्माण्ड अन्तर्वर्तिनां वर्तन्ते, यावन्ति नेत्राणि तानि सर्वाण्यपि भगवतो नेत्राणि इत्येवं कल्पनं कृत्वा भगवान् स्तूयते अयं सहस्राक्षः इति। सहस्राक्षाय नमः। सहस्रपात् इदमपि पुरुषसूक्तं स्मृत्वैव इदमपि पदमागतं। सहस्रपात्, सहस्राणि पादाः यस्य वर्तन्ते सः सहस्रपात्। पादशब्दस्य पत् इति आदेशो भवति, अतः सहस्रपात् इति भवति। सहस्रपदे नमः इति चतुर्थ्यां प्रयोक्तव्यं। पदधातोः घञि प्रत्यये कृते पादशब्दः जायते, अनन्तरं तस्य पदादेशो भवति, तथा च सहस्रपात् इति जायते। सहस्रपदे नमः इति चतुर्थ्यां प्रयोक्तव्यं। सहस्रशब्दोऽपि कथं निष्पादनीयः इत्युक्ते अनेकत्र सहस्रशब्दः आगतः इदानीं। तत्र सः इत्येतत् पूर्वकः सरधातुः, सरधातोः सहस्रम् इति शब्दो भवति। तत्र व्याकरणशास्त्ररीत्या व्युत्पत्तिर्न भवति, अतः निरुक्तशास्त्ररीत्या कथञ्चित् पदस्य निष्पत्तिः वक्तव्या भवति। सहस्रम् इति शब्दस्य